प्रणमामि महोदयः। प्रणमामि आचार्य। सर्वेभ्यः प्रणामः। प्रणमामि महोदय। प्रणामः। केवलम् अधुना पर्यन्तं षड् जनाः एव सन्ति, तत्र अहमपि एकः। इदानीं महोदय प्रारम्भं कुर्मः। अस्तु महोदय। सर्वेभ्यः अस्मिन् दशरूपकवर्गे सर्वेषां नमस्कारः। सर्वेभ्यः नमस्करोमि। अद्य महोदयः अहमेव करोमि, कमपि न उक्तवान् अस्मि अहम्, अतः करोमि इदानीम्। आम्। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः, गुरुः साक्षात् परं ब्रह्म, तस्मै श्रीगुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी, विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्, संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते अजन्, आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। नमो नमः सर्वेभ्यः। इदानीम् अद्यतन अस्मिन् दशरूपकरहस्योद्घाटनवर्गे अहम् आचार्यान् महोदयान् अद्यतन व्याख्यानस्य कृते सादरं प्रार्थयामि। महोदयः। धन्यवादः। वन्दे संस्कृतमातरम्। परन्तु श्वः अस्माकं स्वतन्त्रता दिवस
समारोहः भविष्यति तस्मिन् दिवसे वन्दे भारत मातरं सर्वदैव वन्दे भारत मातरं सम्प्रत्यपि त्रिवादनतः दूरदर्शने सरदार इति चलच्चित्रम् आगच्छति अहं तमेव पश्यन् आसम् अस्तु प्रायः जनाः आगताः सन्ति ये नियमिताः सन्ति अहं ह्यः एकां वार्ताम् उक्तवान् आसम् यत् केन प्रकारेण बैंकॉक नगरे यत् विमानपत्तनम् अस्ति तत्र समुद्रमन्थनस्य दृश्यमस्ति परन्तु बहुवारं प्रयत्ने कृते अपि तस्मिन् समये स्मरणं नाभवत् यत् विमानपत्तनस्य किं नाम अस्ति पश्चात् मीना महोदया उक्तवती परन्तु कोऽपि कथयिष्यति किं विमानपत्तनस्य बैंकॉक नगरस्य अर्थात् थाईलैंड देशस्य यत् राजधान्यां विमानपत्तनम् अस्ति तस्य किं नाम अस्ति कोऽपि जानाति तस्य नाम अस्ति सुवर्णभूमिः पूर्णतया संस्कृतं नाम सुवर्णभूमिः अस्माकं विमानं यदस्ति तत् कथ्यते एयर इंडिया परन्तु इंडोनेशियायाः विमानस्य नाम किमस्ति कोऽपि कथयिष्यति तस्य नाम अस्ति गरुड चिन्तयतु इत्थं कथम् अस्माकं संस्कृतिः न केवलं न्यूनातिन्यूनं सम्पूर्णे एशिया महाद्वीपे तु अस्ति एव भवतु अधुना प्रयत्नं कुर्मः यत् दशरूपकस्य तृतीयस्य प्रकाशस्य समापनं भवेत् इति पश्यामः किं भवति तर्हि समवकारः अभवत् समवकारविषये अस्माभिः ज्ञातम् अधुना अस्ति वीथि विषये पूर्वम् आगतमस्ति मिथ्यङ्गानि त्रयोदश मिथ्यङ्गानां विवेचनं जातमस्ति परन्तु अत्र वीथि 10 रूपकेषु एकं रूपकं यत् भवति तद्विषये वीथि तु कैशिकी वृत्तौ सन्ध्यङ्गाङ्कैस्तु भाणवत् रसः सूच्यस्तु शृङ्गारः स्पृशेदपि रसान्तरं युक्ता प्रस्तावनाख्यातैरङ्गैरुद्घात्यकादिभिः एवं वीथि विधातव्या द्वेक प्रयोजिता वीथि तु कैशिकी वृत्तौ वीथि भवति अत्र कैशिकी वृत्तिः स्यात् मुख्यतया कैशिकी वृत्तिः भवेत् वीथि रूपके सन्ध्यङ्गाङ्कैस्तु भाणवत् भाणवत् एव सन्धयः भवेयुः अंगानि भवेयुः पुनश्च अंकाः अपि भवेयुः रसः सूच्यस्तु शृङ्गारः स्पृशेदपि रसान्तरम् कैशिकी वृत्तिः अस्ति अतएव शृङ्गार रसः भवेत् परन्तु अत्र उक्तमस्ति यत् रसः सूच्यस्तु शृङ्गारः
श्रृंगारस्य सूचना अर्थात श्रृंगारस्य पूर्णतः परिपाकः न भवेत्। कस्यापि रसस्य परिपाकः केन प्रकारेण भवति पूर्णतया तत्र विभावानुभाव व्यभिचारी भावः भवन्ति अतेन स्थायी भावः रसः जायते। तर्हि एतेषां सर्वेषां समवायेनैव कोऽपि रसत्वं प्राप्नोति। अत्र उक्तमस्ति रसः सूच्यस्तु श्रृंगारः स्पृशेदपि रसान्तरम् अर्थात सूच्यः रसः श्रृंगारः अर्थात स्पष्टतया श्रृंगार रसः न भवेत्। अर्थात एते भावाः ये सन्ति तेषु भावेषु कश्चित् भावः न्यूनः स्यात् सम्यक् रूपेण परिपाकः तस्य न जातः स्यात्। इत्थं श्रृंगार रसः सूच्य रूपेण भवेत् अर्थात श्रृंगार रसः भवेत् परन्तु बहु स्पष्टता तत्र न स्यात्। ऐथमेव स्पृशेदपि रसान्तरम् अन्य रसानामपि स्पर्शः भवेत् अर्थात कोऽपि रसः बहु सम्यक् रूपेण तत्र न भवेत्। रसः भविष्यन्ति परन्तु कस्यापि रसस्य पूर्णतः परिपाकः तत्र न भवति। अग्रे अस्ति युक्ता प्रस्तावनाख्यातैः अंकैः उद्घाट्यकादिभिः। युक्ता प्रस्तावना प्रस्तावना तत्र योजनीया भवेत् अर्थात आमुखं तत्र भवेत्। ख्यातैः अंकैः उद्घाट्यकादिभिः अंगैः इदं ख्यातं भवेत्। तत्र प्रस्तावनायाः केचन भेदाः पृष्ठभागे कृताः सन्ति। तर्हि तत्र उद्घाट्यकं यद् भवति प्रस्तावनाङ्गं तेन अंगेन युक्तं प्रस्तावना तत्र भवेत्। इत्थम् उद्घाट्यकेन उद्घाट्यक इति प्रस्तावनया तत्र आमुखं भवेत्। अग्रे अस्ति एवं वीथि विधातव्या द्वेक पात्र प्रयोजिता। अनेनैव प्रकारेण वीथि विधातव्या वीथि इति रूपकस्य प्रयोगः करणीयः। तत्र द्वेक पात्र प्रयोजिता द्वि एक पात्र प्रयोजिता पात्रद्वयं भवेत् एकमेव पात्रं भवेत्। भाणे किं भवति एकमेव पात्रं भवति स एव एकालाप रूपेण आकाशभाषितद्वारा श्रवणं करोति तस्य पुनः उत्तरं ददाति उत्तरं प्रत्युत्तरं स एव एकः एव ददाति। परन्तु अत्र किमस्ति यत् एकः कोऽपि पात्ररूपेण भवेत् अथवा पात्रद्वयम् अधिकाधिकं पात्रद्वयं तत्र भवेयुः। इत्थं वीथि मध्ये अपि भाणवत् एव प्रायः सर्वं वस्तु भविष्यति। अतएव पुनः एकवारं पश्यामः वीथि तु कैशिकी वृत्तौ कैशिकी वृत्तिः तत्र स्यात् वीथि मध्ये संध्यङ्गाङ्कैस्तु भाणवत् संधि तत्र सम्भवतः सन्धयः त्रयः सन्ति मुखं प्रतिमुखं गर्भश्च तथैव अत्रापि भवेत्। अंगानि तथैव भवेयुः पुनश्च अंकः अपि तथैव तत्र भाणे तु एकमेव एकः एव अंकः भवति तथैव अत्रापि एकः अंकः भवेत्। आचार्य सन्धिद्वयमस्ति तत्र भाणे सन्धिद्वयमस्ति मुखं निर्वहणं च भवतु। तर्हि तथैव अत्रापि सन्धिद्वयं भवेत् अर्थात् मुखसन्धिः भवेत् पुनश्च अन्ते निर्वाणसन्धिः स्मृतम्। तर्हि इत्थं
सन्धिद्वयं भवेत् अंगानि तथैव भवेयुः पुनः अंकः तथैव भवेत् भाणवत् रसः सूच्यस्तु श्रृंगारः विषयदपि रसान्तरम् अस्मिन् विषये स्पष्टतया मया उक्तमस्ति युक्ता प्रस्तावनाख्यातैरङ्कैरुद्घाट्यकादिभिः प्रस्तावना तत्र भवेत् आमुखं तत्र भवेत् परन्तु आमुखे उद्घाट्यक रूपेण प्रस्तावना यः भेदः भवति सः भेदः अत्र भवेत् एवं वीथि विधातव्या अनेन प्रकारेण वीथि भवेत् अद्वैक पात्र प्रयोजिता द्विपात्र भवेत् अथवा एकमेव पात्र भवेत् इत्थं वीथि भवेत् अत्र नान्दी टीकायां तेन उक्तमस्ति रामजी उपाध्यायन धनंजय के अनुसार श्रृंगार रस वीथि में सूच्य होता है और अन्य रसों का स्पर्श मात्र होता है इसके विपरीत भरत की उक्ति है कि वीथि सर्वलक्षणाढ्या होती है भरतः कथयति यत् सर्वलक्षणाढ्या वीथि भवति परंतु अत्र मर्यादा अस्ति धनंजय ने वीथि को संधि संध्यंग और अंक की दृष्टि से भाण के समान बताया है इससे भाण के अधम कोटि के नायक की वीथि में संभावना होती है भाणे अधम कोटिकम पात्रम भवति वह ठीक नहीं है भरत के अनुसार वीथि में उत्तम मध्यम और अधम तीनों प्रकार के नायक होते हैं वीथे महिमा अभिनव गुप्तेन उक्तमस्ति नाटकादि भाणांत समस्त रूपकोपजीव्यत्वात् वीथिं लक्षयति अतः इत्थं नाटकवत् बहु विषया भवन्ति इत्थं तत्र अस्ति भवति अग्रे अस्ति उत्सृष्टाङ्कः नवमं रूपकं भविष्यति इह मृगः दशमं रूपकं भविष्यति अनेन प्रकारेण समाप्तिः भविष्यति तर्हि उत्सृष्टाङ्कः किमस्ति उत्सृष्टाङ्के प्रख्यातं वृत्तं बुद्ध्या प्रपञ्चयेत् रसस्तु करुणः स्थायी नेतारः प्राकृतानरः नराः भाणवत् सन्निवृत्त्यङ्गैः युक्तः स्त्री परिदेवितैः वाचा युद्धं विधातव्यं तथा जय पराजयौ उत्सृष्टाङ्के प्रख्यातं वृत्तं प्रख्यातं वृत्तं प्रख्यात कथा वस्तु उत्पाद्यं न भवेत् प्रख्यातं अर्थात रामायण महाभारतादिषु यत् विवेचितम् अस्ति तादृशं कथा तादृशी कथा भवेत् तर्हि उत्सृष्टाङ्के प्रख्यातं वृत्तम् अबुद्ध्या प्रपञ्चयेत् परन्तु नाटककारः यः भवेत् सः बुद्ध्या प्रपञ्चयेत् बुद्ध्या किञ्चित् तत्र योजनमपि कुर्यात् अनेन प्रकारेण मिश्र रूपेण इदं जातम् इति प्रतीयते परन्तु मिश्रं तथा न भवेत् मुख्यतया प्रख्यातता भवेत् परन्तु नाटककारः किञ्चित् तत्र योजयितुं शक्नोति यद्यपि नाटकेष्वपि इत्थं भवति नाटकानि अपि पूर्णतया चिन्तयतु यत् रामायणाश्रितं नाटकम् अस्ति किमपि तर्हि किं सर्वं रामायणे अस्ति तस्यैव उल्लेखः भवति नाटकेषु परिवर्तनं कुर्वन्ति यथा प्रतिभानाटके एव केन प्रकारेण परिवर्तनं प्रतिभादृश्यं तु तत्र नास्ति रामायणे परन्तु अत्र तेन दत्तम् अस्ति इत्थं नाटककारः परिवर्तनं कुर्वन्ति करणीयमपि अत्र उक्तमस्ति उत्सृष्टाङ्के प्रख्यात रूपेण तथा भवेत् परन्तु नाटककारः स्वबुद्ध्या किञ्चित् तत्र प्रपञ्चयेत् रसस्तु करुणः स्थायी नेतारः प्राकृतानरः करुणः स्थायी रसरूपेण भवेत् करुण एव अंगिरसरूपेण भवेत् अन्येतारः प्राकृतानरः
नायका अत्रापि नेतारः अस्ति, अतः नायका कति नायकाः अत्र लिखितं नास्ति। तर्हि नेतारः प्राकृताः नराः, प्राकृताः नराः अर्थात् सामान्याः, बहु उत्कृष्टाः नराः भविष्यन्ति। तो हम इत्थं भविष्यति इति न प्रतीयते, यतोहि प्रख्यात कथा वस्तु अस्ति, प्रख्यात कथा वस्तुनि तो ये नराः भविष्यन्ति ते तु उत्कृष्टाः भविष्यन्ति, परन्तु अत्र किमस्ति यत् सामान्याः नराः नायकरूपेण भवेयुः। अस्तु, भाणवत् सन्धिवृत्यङ्गैः युक्ता स्त्रीपरिदेवितैः, भाणवत् सन्धिवृत्यङ्गैः युक्तः भाणवति तथैव अत्रापि सन्धि भवेत्। तत्र भाणे यथा मुखं निर्वाणं च सन्धिद्वयं तथैव अत्रापि भवेत्। पुनः भाणवत् सन्धि वृत्तयः युक्तः, वृत्तयः तथैव भवेयुः, अङ्गानि च तथैव भवेयुः। इत्थं युक्तः। पुनश्च एकं विशिष्टं किञ्चिदस्ति, स्त्री परिदेवितैः, स्त्रियः तत्र रोदनं कुर्युः। करुणरसः अस्ति न, रसस्तु करुणः स्थायी, तर्हि करुणरसः अस्ति, करुणरसस्य नाटकम् अस्ति, करुणरसस्य इदं रूपकम् अस्ति। तर्हि अत्र नारीणां रोदनम् अपि भवेत्। वाचा युद्धव्यं तथा जय पराजयौ, वाचा युद्धं विधातव्यं, वाण्या एव युद्धं विधातव्यम्। अर्थात् युद्धभूमौ गत्वा युद्धादिकं न भवेत्, अपि तु वाण्या एव युद्धस्य स्थितिः आगच्छेत्, तेनैव कस्यापि जयः भवेत्, कस्यापि पराजयः भवेत्। केन प्रकारेण भविष्यति इति तु नाटककाराः करिष्यन्ति, रूपकाराः करिष्यन्ति, परन्तु अत्र उत्सृष्टाङ्के इत्थमेव उक्तमस्ति। उत्सृष्टाङ्कः एव अङ्कः अपि कथ्यते। केवलम् अङ्क इति नाम यदि वयं स्वीकुर्मः तर्हि अङ्क अपि रूपकम् अस्ति, उत्सृष्टाङ्कः तस्य अपरं नाम अस्ति। भवतु, पुनः एकवारं पश्यामः। उत्सृष्टाङ्के प्रख्यातं वृत्तं बुद्ध्या प्रपञ्चयेत्, उत्सृष्टाङ्के वृत्तं प्रख्यातं स्यात्। नाटककारः बुद्ध्या तत्र किञ्चित् प्रपञ्चं कुर्यात्, अर्थात् किञ्चित् योजयेत्, योजनं कुर्यात्। रसस्तु करुणः स्थायी, करुणरसः स्थायी रूपेण तत्र भवेत्। अत्र अन्ये रसाः भवेयुः, अस्य उल्लेखः नास्ति, परन्तु अन्ये रसाः तु आवश्यकतानुसारम् आगमिष्यन्ति एव, परन्तु उल्लेखः अत्र नास्ति। अस्तु, रसस्तु करुणः स्थायी, नेतारः प्राकृताः नराः, प्राकृताः नराः सामान्याः नराः अर्थात् अधमाः नराः। यदि वयं कथयामः तर्हि अधमाः नराः अर्थात् अति सामान्याः नराः तत्र नायकरूपेण भविष्यन्ति, नायकाः भविष्यन्ति, नेतारः भविष्यन्ति। भाणवत् सन्धिवृत्यङ्गैः युक्तः स्त्रीपरिदेवितैः, भाणवत् एव यथा भाणे भवति तथैव अत्र सन्धयः भविष्यन्ति, वृत्तयः भविष्यन्ति, अङ्गानि च तथैव भविष्यन्ति। इत्थं स्त्रीपरिदेवितैः, नारीभिः रोदनम् अत्र स्वीकार्यं भवेदिति, नारीणां रोदनम् अत्र योजनीयम् इति।
पुनः अग्रे अस्ति वाचा युद्धं विधातव्यं वाण्या एव अर्थात युद्ध भूमौ गत्वा साक्षात् युद्धं न भवेत् अपितु वाण्या एव युद्धं विधातव्यम् तेनैव प्रकारेण कस्यापि जयः कस्यापि पराजयः अभवत् इति प्रदर्शनीयः भवत् इत्थं उत्कृष्टाङ्करूपेण उदाहरणं कुत्रापि मिलिष्यति परन्तु किमपि उदाहरणम् अत्रापि सम्भवतः न दत्तमस्ति अस्तु अत्र नांदी टीका यत्र अत्र अस्ति यत् तत्र किं लिखितमस्ति शोक करने वाली स्त्रियों को उत्सृष्टिका कहते हैं अच्छा अतएव उत्सृष्टिका उत्सृष्टांक इति उनकी विशेषता के कारण इस प्रकार के रूप को उत्सृष्टांक कहते हैं इसका अन्य नाम अंक है उत्सृष्टिका कथ्यते नारीणां रोदनम् अतएव अस्य नाम उत्सृष्टांकः भवतु भरत के अनुसार इसमें प्रख्यात वृत्त होना चाहिए अपवाद रूप से अप्रख्यात वस्तु भी कथा होती है परंतु अत्र अस्ति यत् अपवाद रूपेण अप्रख्यात कथा वस्तु अपि भवितुमर्हति धनंजय का यह कहना है कि उत्सृष्टांक के प्रख्यात वृत्त का बुद्धि से प्रपंच करना चाहिए व्यर्थ ही है क्योंकि सभी कथाओं में नित्य नए कल्पित संविधानों को इस सभी प्रकार के रूपकों में कभी जोड़ता ही है यथा हम उक्तवान् एव यत् प्रतिमा नाटके प्रतिमा दृश्यं योजितमस्ति हासेन तस्य प्रयोगः रामायणे वाल्मीकिरामायणे नास्ति तर्हि ऐसा रामजी उपाध्याय लिखते यत् बुद्ध्या प्रपञ्चयेत् इति यथा धनंजयेन उक्तमस्ति तस्य का आवश्यकता तु स्वबुद्ध्या किंचित किंचित तत्र योजयन्ति एव अतएव अस्य आवश्यकता नास्ति अहमपि तथैव चिन्तयामि यत् बुद्ध्या प्रपञ्चयेत् इत्यस्य आवश्यकता नास्ति अस्तु नेतारः पद का प्रयोग महासामान्य वचनात्मक है अर्थात सभी कथा पुरुष नेतारः से संकेतित उद्दृष्टांत में युद्ध का समारंभ होना ही नहीं चाहिए ऐसी भारत की मान्यता भरता कथयति उद्दृष्टांके युद्धस्य स्थितिः नागच्छति इसकी कथा युद्धोत्तर होती है द्वयोः मध्ये भेदः धनंजयः कथयति यत् युद्धस्य स्थितिः आगच्छेत् परन्तु तत्र युद्धभूमौ युद्धं न भवेत् अपितु वाण्या एव युद्धस्य स्थितिः आगच्छेत् तेनैव जयः पराजयः परन्तु भारतः इत्थं न करोति भरतः कथयति यत् उत्सृष्टाङ्कस्य कथा युद्धोत्तरस्य कथा अर्थात् युद्धं समाप्तमस्ति अर्थात् यथा चिन्तयतु महाभारतयुद्धं समाप्तं महाभारतयुद्धानन्तरं यदि किमपि भवति तत् भविष्यति उत्सृष्टाङ्के उत्सृष्टांक में युद्ध का समारंभ होना ही नहीं चाहिए ऐसी भरत की मान्यता है इसकी कथा युद्धोत्तर होती है जैसे महाभारत के स्त्री पर्व की कथा है ऐसी स्थिति में वाचा युद्ध और जय पराजय की चर्चा अप्रासंगिक होने के कारण चिंत्य है अत्र उदाहरण रूपेण दत्तमस्ति यत् यथा महाभारते स्त्री पर्व अस्ति स्त्री पर्व मध्ये किं मुख्यतया अस्ति वर्णितं तस्मिन् विषये अहं न स्मरामि परन्तु स्त्री पर्वणि सम्भवतः इदमेव स्यात् यत् युद्धं समाप्तं युद्धानन्तरं किम् अभवत् ये योद्धारः आसन्
ते सर्वे मृता। तर्हि गृहेषु विधवा नार्यः आसन्, एषा एव स्थितिः तु जाता आसीत्। स्वयं पाण्डवपक्षे अपि पंच पाण्डवातिरिक्तं कोऽपि अवशिष्टः नासीत्। सर्वेषां पाण्डवानां पुत्राः मृता। कौरवेषु शतपुत्राः आसन् धृतराष्ट्रस्य, परन्तु 99 पुत्राः मृताः। केवलम् एकः यः पाण्डवपक्षे आगतः आसीत्, सः एव जीवितः आसीत्। अनेन प्रकारेण तस्मिन् महायुद्धे प्रायः जनाः मृताः आसन्। तस्मिन् समये किं जातम् अभविष्यत्? तस्मिन् समये निश्चयेन नारीणां रोदनं सर्वत्र अभविष्यत्। सम्प्रत्यपि अहं यत् चलच्चित्रं पश्यामि स्म, तत्र इदमेव वर्णनम् आसीत्। केन प्रकारेण एकः तु जनः कथयति यत् अस्माभिः स्वतन्त्रता न प्राप्ता, अपि तु तस्मिन् दिवसे देशद्वयम् अभवत्, विभाजनं केवलं जातमस्ति। भारतवर्षः स्वतन्त्रः न जातः, अपि तु भारतस्य विभाजनं तस्मिन् दिवसे अभवत्। इत्थं तस्मिन् अत्र जनाः मृताः अभवन्, तदा नारीणां रोदनं तु भविष्यत्येव। यदा युधिष्ठिरः राज्यासने उपविष्टः, तस्मिन् समये एषा कथा आगच्छति यत् चार्वाक नामकः एकः ऋषिः तत्र आगतः। सः उक्तवान्, युधिष्ठिरं प्रति उक्तवान् यत् त्वं किमर्थं राजा? राजा तु आसीत् दुर्योधनः। यावत् काल पर्यन्तं सः राजा आसीत्, तावत् काल पर्यन्तं सः सुखपूर्वकं आनन्दपूर्वकं राज्यं कृतवान्। भवान् अधुना राजा अस्ति, तत्र केषां राजा? एते बालकाः रोदनं कुर्वन्ति, यतोहि तेषां पिता जनकः मृतः। नारीणां रोदनं प्रचलति। तर्हि इत्थं या स्थितिः भवति, सा स्थितिः उत्कृष्टाङ्कस्य भवेत् इति भरतस्य मतमस्ति। अतएव यदि इत्थं नाटकानि भवेयुः, रूपकाणि भवेयुः, तदा उत्कृष्टाङ्करूपेण एषा कथा भवितुम् अर्हति। एतादृशं रूपकम् उत्कृष्टाङ्करूपेण भवेत्। अस्तु, अग्रे भवामः। अन्तिममस्ति ईहामृगः। मिश्रमीहामृगे वृत्तं चतुरङ्कं त्रिसन्धिमत्, नरदिव्यावनियमान् नायकप्रतिनायकौ, ख्यातौ धीरोद्धतावन्त्यो विपर्यासादयुक्तकृत्, दिव्यस्त्रियमनिच्छन्तीम् अपहारादिनेच्छतः, शृङ्गारहासमप्यस्य किञ्चित् किञ्चित् प्रदर्शयेत्, संरम्भं परमानीय युद्धं व्याजान् निवारयेत्, वधप्राप्तस्य कुर्वीत वधं नैव महात्मनः। ईहामृगः किं भवति? मिश्रम् ईहामृगे वृत्तम्। साक्षात् अत्र स्पष्टतया उक्तमस्ति यत् वृत्तं मिश्रं स्यात्, अर्थात् प्रख्यातमपि स्यात्, कल्पितमपि स्यात्। इत्थं द्वयोः मेलनं कृत्वा वृत्तं भवेत्। तर्हि अत्र
मिश्रम वृत्तम भवेत्। चतुरंकम त्रिसंधिमत् तत्र चत्वारः अंका भवेयुः संधे च त्रयः। मुखम प्रतिमुखम निर्वहणम च निर्वहणम तो भविष्यत्येव मुखम तो भविष्यत्येव। तर्हि मुखम भवेत् प्रतिमुखम भवेत् अन्ते गत्वा निर्वहणम भवेत्। तर्हि मिश्रम यः मृगे वृत्तम चतुः अंकम त्रिसंधिमत् नर दिव्यावनियमान नायक प्रतिनायकौ। नायक प्रतिनायकौ कीदृशौ भवेयुः? तत्र अस्ति नर दिव्यावनियमौ। नरः भवेत् अथवा दिव्यः। तत्र नियमः अनियमः भवेत्। अर्थात एकः भवति नायकः अपरः भवति प्रतिनायकः। तर्हि नायकः भवेत् दिव्यः प्रतिनायकः भवेत् नरः अथवा नरः भवेत् दिव्य नायकः दिव्यः भवेत् प्रतिनायकः। इत्थं किमपि भवितुमर्हति। अत्र अनियमः भवितुमर्हति। तर्हि नर दिव्यावनियमान् नायक प्रतिनायकौ पुनश्च ख्यातौ धीरोद्धतावन्त्यो विपर्यासादयुक्तकृत्। एषा अत्र उक्तमस्ति ख्यातौ धीरोद्धतौ द्वावपि धीरोद्धतौ ख्यातौ। नायक प्रतिनायकौ धीरोद्धत रूपेण आस्था अन्त्यो विपर्यासाद अयुक्तकृत्। विपर्यासाद अयुक्तकृत्। विपर्यासाद अर्थात भिन्नतया अत्र व्यवहारे कृते तत्र विपर्यासः भवेत्। अत्र किमपि परिवर्तनं कर्तुं शक्यते। पुनश्च अग्रे अस्ति दिव्यस्त्रियम् अनिच्छन्तीम् अपहारादिनेच्छतः। दिव्यस्त्रियम् अनिच्छन्तीम् दिव्यस्त्रियम् अपहारादि न इच्छतः। अनिच्छतः अपहारादि अपहार दिनेच्छतः। इच्छा नास्ति परन्तु तस्य अपहरणं करणीयम्। यस्याः स्त्रियः अपहरणं भवेत् सा इच्छां न करोति। यथा श्रीकृष्णेन सुभद्रायाः अपहरणं कृतं तत्रापि अपहरणम् अस्ति। परन्तु तत्र यत् अपहरणम् अस्ति तत्र सुभद्रायाः सुभद्रायाः तत्र एषः अपहरणम् अर्जुनः कृतवान् आसीत्। तदा तत्र सुभद्रायाः इच्छा आसीत् परन्तु अत्र इच्छा न भवेत्। अनिच्छतः स्त्रियः दिव्यस्त्रियः अपहरणं तत्र इहामृगे भवेत्। अतएव श्रृंगाराभासमप्यस्य किंचित किंचित प्रदर्शयति। तत्र अतएव श्रृंगाराभासः भविष्यति। श्रृंगारः तु भविष्यत्येव नहि। यतोहि आलम्बन विभावस्य स्थितिः नास्ति। आलम्बन विभावे किं भवति? नायकः नायकस्य नायिकां प्रति नायिकाया नायकं प्रति इच्छा भवति परन्तु अत्र तु नायिका इच्छां न करोति। अतएव आलम्बन विभावः अत्र सम्यक् रूपेण नास्ति। तथापि श्रृंगाराभासः तु तत्र भवत्येव। अतएव श्रृंगाराभासमप्यस्य किंचित किंचित प्रदर्शयेत्। अतएव किंचित किंचित श्रृंगाराभासरूपेण तस्य प्रदर्शनं भवेत्। पुनः अग्रे अस्ति
संरंभम परमानीय युद्धम व्याजान निवारये। संरंभम परम आनीय, अत्यधिकम संरंभम आनीय, अर्थात युद्धस्य स्थिति पूर्णतया आगच्छति, अर्थात निश्चयेन अधुना युद्धं भविष्यति, एतादृशी स्थितिः भवेत्, परन्तु युद्धं व्याजान् निवारयेत्। केनापि व्याजेन, केनापि प्रकारेण युद्धस्य निवारणं भवेत्, युद्धं न भवेत्। इत्थमेव वधप्राप्तस्य कुर्वीत वधं नैव महात्मनः। महात्मनः वधः यद्यपि आगतः अस्ति, प्राप्तः अस्ति, परन्तु महात्मनः वधं तत्र न प्रदर्शनीयम्। यतो हि अस्माकं उपकाराणि यानि भवन्ति तानि सुखान्तानि भवन्ति। अतएव वधस्य यद्यपि स्थितिः आगच्छति, परन्तु यतो हि सः महात्मा रूपेण अस्ति, सः उत्कृष्टः अस्ति, अतएव तस्य वधः न प्रदर्शनीयः भवेत्। परन्तु पाश्चात्य जगति किं भवति? पाश्चात्य जगति यत् ट्रेजेडी भवति, ट्रेजेडी एव महत्वपूर्णं भवति, अतएव दुःखान्त नाटकानि तत्र सन्ति। दुःखान्त नाटकेषु किं भवति? तत्रैव रङ्गमञ्चोपरि एव यः कोऽपि जनः घातितः भवति, परन्तु ये दर्शकाः भवन्ति, रङ्गशालायां ये सामाजिकाः भवन्ति, सहृदयाः भवन्ति, तेषां मनसि एषः भावः भवति यत् एषः यः हन्यते सः निरपराधः अस्ति, अतएव तस्य वधेन करुणा उत्पद्यते। तर्हि इत्थं दुःखान्त नाटकानि भवन्ति पाश्चात्य जगति, परन्तु अस्माकं भारते संस्कृत नाट्य साहित्ये रूपकाणि सुखान्तानि स्वीक्रियन्ते। अतएव अत्रापि अस्ति इहामृगेऽपि किं भवति, यत् वधस्य स्थितिः आगच्छति, तथापि वधस्य प्रदर्शनं वधः न क्रियते। तर्हि इत्थम् इहामृगे एते विषयाः भवन्ति। पुनः एकवारम् उच्यते, मिश्रमिहामृगे वृत्तं चतुरङ्कं त्रिसन्धिमत् इहामृगे मिश्रं वस्तु वृत्तं भवेत्। प्रख्यातमपि किञ्चित् स्यात्, कल्पितमपि किञ्चित् स्यात्। चतुरङ्कं चत्वारः अङ्काः भवेयुः, त्रिसन्धिमत् सन्धित्रयं भवेत्। नरदिव्यावनियमान् नायकप्रतिनायकौ, नरः दिव्यः वा नायकः प्रतिनायकः वा, अर्थात् अत्र अनियमः भवेत्। नरः यदि नायकः अस्ति, दिव्यः प्रतिनायकः भविष्यति, दिव्यः यदि नायकः अस्ति, नरः प्रतिनायकः भवितुम् अर्हति। इत्थम् अत्र इहामृगे नायककल्पना भवेत्, नायकस्य स्थितिः भवेत्। ख्यातौ धीरोद्धतौ, अत्र धीरोद्धतौ ख्यातौ द्वावपि धीरोद्धतरूपेण स्युः। अन्त्यो विपर्यासाद् अयुक्तकृत्, सम्यक् रूपेण कार्यं यः न करोति सः अयुक्तकृत्। अर्थात् इत्थं किमपि कार्यं सञ्जातं, परन्तु सः कर्तुम् इच्छति नहीं, परन्तु
भाग्यवशात् इदं कार्यं संवृत्तं पाश्चात्यजगति अपि दुःखान्तनाटकानि यानि भवन्ति तत्रापि एतादृशी स्थितिः भवति यत् नायकः यः भवति तेन किमपि इत्थं कार्यं क्रियते यत् सः कर्तुम् इच्छति न परन्तु कृतं कृतं तदा तस्य लाभं प्राप्नुवन्ति ये विरोधिनः भवन्ति ते वस्तुतः यदा अहं पाश्चात्य नाटकस्य उल्लेखं करोमि दुःखान्तनाटकस्य उल्लेखं करोमि तस्मिन् समये मम मनसि जूलियस् सीजर् इति नाटकम् आगच्छति यतोहि जूलियस् सीजर् अस्माभिः पठितम् अस्ति अतः एव अच्छा भवतु शेक्स्पियर् महोदयेन कति नाटकानि लिखितानि सन्ति कोऽपि कथयिष्यति 150 होंगे। 150 कति नाटकानि 50 भवितुमर्हति। कुतः भवान् ज्ञातवान् भो न जानाति तर्हि मौनमेव अवलम्बितव्यं कदापि इत्थं न भवेत् यत् ज्ञानं नास्ति अन्तु शिक्षा अस्ति न तं न कथयतु यदि नास्ति ज्ञानं कथयतु केवलं 37 नाटकानि तेन केवलं न कथयामि 37 नाटकानि बहूनि अभवन् तर्हि 37 नाटकानि तस्य सन्ति एतत् अतिरिक्तं किमपि तेन लिखितमस्ति किम् भवितुमर्हति। मया श्रुतं 37 नाटकानि सन्ति। आम् प्रमुखनाटकानि भवितुमर्हन्ति अन्यत् नहि 37 नाटकानि सन्ति तदतिरिक्तं तेन कानिचित् सोनेट् इति लिखितानि सन्ति सोनेट् मध्ये 14 पङ्क्तयः भवन्ति सोनेट् अपि द्विविधं भवति शेक्स्पियरियन् सोनेट् किमपि अन्यत् अस्ति तत्र अस्ति किं चतुः पङ्क्तीनां त्रैविध्यं तर्हि 12 पङ्क्तिः अभवत् पङ्क्तिद्वयम् इत्थं 14 पङ्क्तीनां सोनेट् भवति परन्तु द्वितीयं प्रकारम् अस्ति तत्र 8 पङ्क्तयः एकत्र भवन्ति पुनः 7 पङ्क्तयः भवन्ति इत्थं 14 पङ्क्तयः भवन्ति तर्हि कानिचित् सोनेट् अपि तेन लिखितानि सन्ति शेक्स्पियर् महोदयेन परन्तु सोनेट् इत्यस्य संख्या अल्पी एव अस्ति इत्थं 37 नाटकानि तेन लिखितानि सन्ति तत्र दुःखान्तनाटकानि अधिकानि सन्ति परन्तु सुखान्तनाटकानि अपि सन्ति यथा तत्र मर्चेण्ट् आफ् वेनिस् अस्ति तत् सुखान्तनाटकम् अस्ति भवतु तर्हि इत्थम् इदम् अभवत् अत्र नांदी टीकायां ऐसा लिखति धनंजय और भरत की इहामृग विषयक परिभाषाएं बहुधा भिन्न है नीचे की तालिका से बिंदु स्पष्ट होते हैं भरत का मत है कि इहामृग की कथा सुविहित होती है धनंजय का मत है कि इहामृग की कथा मिश्र कोटि की होती है भरतः कथयति यत् इहामृग की कथा वस्तु में एक अंक होता है अत्र उक्तमस्ति इहामृग की कथा 4 अंकों में प्रपंचित भरतः कथयति यत् इहामृगे केवलम् एकः अङ्कः भवति परन्तु एषः कथयति यत् 4 अङ्काः भवन्ति
वस्तु नहीं अधुना अस्ति कथावस्तु में दो संधियां होती है, मुख और निर्वहन। एक अंक में दो ही संधियां संभव है। इति भरता कथयति, परंतु ऐसा कथयति तीन संधियां होती है, मुख प्रतिमुख और निर्वहन। भरता कथयति यत् नायकः केवलं दिव्यः भविष्यति, देवता एव भविष्यति, परंतु अत्र धनंजय कथयति यत् नायक नर या देवता कोई भी हो सकता है। अस्तु इति तृतीयः प्रकाशः समाप्यते। अत्र इत्थं विचिन्त्य दशरूपकलक्ष्यमार्गम् आलोक्य वस्तु परिभाव्य कवि प्रबन्धान् कुर्यादयत्नवद अलङ्कृतिभिः प्रबन्धं वाक्यैरुदार मधुरै स्फुटमन्तवृत्तैः। अधुना समापयामि। इत्थं तृतीयः प्रकाशः समाप्तः अस्ति। चतुर्थः प्रकाशः अवशिष्टः, यत्र रसविवेचनमस्ति। पुनः मया एकः स्थापनीयः अस्ति यत् श्वः तु अस्माकं स्वतन्त्रता दिवसः अस्ति। अत एव चिन्तयामि यत् भवन्तः सर्वे तस्मिन् दिवसे स्वतन्त्रतायाः उत्सवं स्वीकुर्वन्तु। अत एव श्वः एषः कार्यक्रमः न भवेत्, परश्वः भवेत्। किं आं महोदय, आम्। कीदृशी इच्छा? अपुन समीचीनं समीचीनं समीचीनमस्ति। तर्हि परश्वः पुनः मिलामः, परन्तु अधुना प्रश्नाः भवेयुः, जिज्ञासाः भवेयुः। आमां नमो नमः महोदय। मम पूर्वतन एव प्रश्नः अस्ति। वीथि एकः रूपकस्य भेदः अपि वर्तते, वीथ्याङ्गानि अपि वर्तन्ते। तो अस्मिन् विषये किं रूपकस्य एकः भेदः अस्ति वीथि। तथैव एकः भेदः यः उत्कृष्टाङ्कः अपि कथ्यते, परन्तु तत्र यथा अङ्काः भवन्ति नाटकेषु, तथैव एकः अङ्कः अपि भवति यत् रूपकं कथ्यते। तथैव वीथ्यङ्गानि, वीथि अर्थात् मार्गम्, अर्थात् मार्गरूपेण इत्थं भवति, परन्तु वीथ्यङ्गानि भिन्नानि सन्ति। अत्र वीथि अस्ति, वीथि इति रूपकमिति। यथा अत्र धनञ्जयेन उक्तमस्ति, तेन कुत्रापि वीथ्यङ्गानां विवेचनम् अत्र वीथि मध्ये न कृतमस्ति, भर्ता अपि न करोति। अतः वीथ्यङ्गानि भिन्नानि सन्ति। तत्र नाम्ना साम्यमस्ति, यथा अङ्के उत्सृष्टाङ्के अपि उत्सृष्टाङ्कः अपि अङ्कः एव अस्ति, तत्रापि द्वयोः मध्ये अङ्कः शब्दः अस्ति, परन्तु द्वयोः मध्ये यथा साम्यं नास्ति, तथैव वीथ्यङ्गानि सन्ति, अवीथि अस्ति रूपकम्। अहं यथा चिन्तयामि एषः एव विषयः अस्ति। समीचीनम् अभवत्। अन्यः कोऽपि? नमो नमः महोदय, पप्पु अस्मि। अत्र इहामृग इति अस्ति, तत्र लिखितमस्ति यत् अपहरणं भवेत् नायिकायाः, तत्र तस्याः इच्छा न भवेत्, तथापि अपहरणं भवेत्, स अपहर्ता कोऽपि दिव्यः पुरुषः वा नरः भवेत् इति। तर्हि किं जयद्रथेन यत् द्रौपदी अपहृता चेत् सः जयद्रथः भवितुम् अर्हति वा? तत्र मृगरूपेण वक्तुं शक्यते। इहा मृगः इत्यस्य कः अभिप्रायः? मृगस्य इहा कथ्या, यथा मृगस्य इहा क्रियते, मृगमरीचिका इति वक्तुं शक्यते, परन्तु सा तु प्राप्यते नहीं।
अतएव एते विषयाः तत्र विवेचिताः स्युः इति इह मृगः अस्ति। भवान् उक्तवान् यत् जयद्रथः यथा कृतवान् आसीत् तर्हि तादृशः विषयः इह मृगस्य वस्तु भवितुम् अर्हति। आं महोदय, तर्हि तादृशः मृगस्य विषयः पुनः पुनः महोदय, यत् तादृशः विषयः यथा जयद्रथः कृतवान्, पुनः रावणेन यत् कृतं सीतायाः अपहरणं, तमपि विषयम् आधृत्य यः मृगस्य रचना भवितुम् अर्हति। वस्तुतः यथा उक्तवान् यत् उदाहरणानि अत्र न दत्तानि सन्ति, किमपि उदाहरणं तु अस्माभिः न प्राप्यते, केवलं लक्षणम् अत्र अस्ति। अतएव नाटककाराः केन प्रकारेण किं विषयम् आधृत्य कीदृशं रूपकं रचयन्ति इति तु नाटककाराणां वैशिष्ट्यं भवति। नाटककाराः इत्थं कर्तुं शक्नुवन्ति यत् इह मृगरूपेण एनं विषयं स्वीकृत्य नाटकस्य इह मृगस्य रचनां कुर्युः। आं महोदय, किन्तु यथा शास्त्रीयग्रन्थः दशरूपकस्य वा नाट्यशास्त्रस्य रचना जाता, तर्हि तस्मात् पूर्वं यः मृगाः अपि भवेयुः इति वयं चिन्तयामः। अहं तु सर्वदैव इत्थमेव कथयामि यत् पूर्वं भाषा भवति तदा व्याकरणं भवति। अतएव नाटकानि बहूनि स्युः तदा तु नाट्यशास्त्रं जातमस्ति। परन्तु अस्माकं दुर्भाग्यं यत् नाट्यशास्त्रात् पूर्वं यानि नाटकानि लिखितानि सन्ति तानि अस्माभिः प्राप्यन्ते, नाम अपि न प्राप्यते। यत्र तत्र नाट्यशास्त्रे कानिचित् नाटकानि तत्र उल्लिखितानि सन्ति, परन्तु नाम्ना एव सन्ति। समुद्रमन्थनम् इत्यादिकं यत् तत्र लिखितमस्ति तानि नाटकानि अधुना न प्राप्यन्ते। अतएव अस्माकं दौर्भाग्यं यत् तानि नाटकानि न प्राप्यन्ते। अतएव इह मृगाः भवेयुः, पूर्वम् इह मृगरूपेण रूपकाणि भवेयुः, तदा तु भरतः इह मृगस्य कल्पनां इह मृग इत्यस्य चर्चां कृतवान् अस्ति। केवलं स्वमनसा इत्थं कर्तुं न शक्यते। आं महोदय, पुनः महोदयः यथा अभिराज राजेंद्र महोदयेन लिखितम् अस्ति एकम् इह मृगस्य नाम रुक्मिणी परिणय। अहं दृष्टवती न। अहमपि रुक्मिणी परिणय इति भवितुम् अर्हति। अङ्कस्य अपि उदाहरणम् अस्ति, तत्र उन्मत्त राघव शर्मिष्ठा ययाति, परन्तु शर्मिष्ठा ययाति प्राप्तं नास्ति। वीथि अपि अस्ति तत्र माधवी, परन्तु अप्रकाशित अस्ति। एषः तस्य अन्वेषणं कृत्वा लिखितवान्। एकमेकम् एव केवलं मात्रम्। रुक्मिणी परिणयः भवितुम् अर्हति, यतोहि रुक्मिण्याः अपहरणं कृतवान् आसीत् श्रीकृष्णः। तदा तस्मिन् समये यः रुक्मिः आसीत्, रुक्मिण्याः भ्राता, सः उक्तवान् आसीत् यत् दुर्योधनेन तस्य विवाहः भविष्यति। शिशुपालेन सह अपहरणं कृष्णेन कृतवान्। अहं प्रातः सर्वदैव प्रतिदिनम् अहं 9 वादनतः 10 वादनपर्यन्तं कृष्ण दिव्यः आसीत्, दिव्यपात्र आसीत्। अहं पश्यामि। नायकः तु नास्ति, स तु नायकः अस्ति। भवतु। सोनेट् विषये अपि ज्ञातुम् इच्छामि। अरे अकस्मात् मम मनसि आगतं सोनेट् विषये युद्धं भवति तदपि स्मरामि।
तत्र संस्कृते अस्ति तत्र किमस्ति सोनेट् संस्कृते अस्ति किं सोनेट् नहीं परंतु अधुना तो आधुनिका ये कवयः सन्ति ते पाश्चात्य जगति ये सन्ति विविधा प्रभेदा तदनुसारं ते अत्रापि लिखितवन्तः सन्ति हाइकु इत्यादिकं बहु अस्ति मया यत् हाइकु संकलनं किम् अस्ति कृतमस्ति महोदय ज्ञातुमिच्छामि हाइकु सम्बन्धे अपि हाइकु किम् अस्ति हाइकु अहं श्रुतमस्ति जापानी परन्तु जानामि न जापानी श्रुता अस्ति कविता भवति जापानी कवितायां केवलं पङ्क्तित्रयं भवति लघु लघु पङ्क्तयः भवन्ति तृतीयौ पङ्क्तौ गत्वा तस्य किमपि वैशिष्ट्यम् आगच्छति अधुना स्मरणे नास्ति यदि कथयिष्यति तर्हि मम पार्श्वे संस्कृतस्यापि बहवः हाइकु सन्ति तर्हि अहं यथा अधुना अहम् उक्तवान् एकस्मिन् दिवसे प्रदर्शितवान् अपि यत् कल्पवल्ली इत्यस्य द्वितीयः भागः मया कृतः अस्ति अधुना शीघ्रमेव सः ग्रन्थः आगमिष्यति तत्र मया अनेका एतादृशा अपि कविताः संकलिताः सन्ति तत्र पाश्चात्य जगति याः कविताः सन्ति तद्वत् अत्रापि ये लिखितवन्तः सन्ति परन्तु अहं सोनेट् इति अत्रापि सोनेट् यथा अहं स्मरामि यथा मया पठितम् अस्ति अस्माकं BA कक्षायां छन्दांसि आसन् पठनार्थं प्रोजोडी रूपेण आंग्ल छन्दांसि भवन्ति स्म रिटोरिक् भवति स्म अलङ्कारः प्रोजोडी रूपेण छन्दांसि भवन्ति स्म तर्हि प्रोजोडी इत्यस्य यदा अहम् अध्ययनं कृतवान् आसम् तस्मिन् समये सोनेट् इत्यस्य अध्ययनं कृतवान् आसम् परन्तु तस्मिन् समये 53 वर्षपूर्वं मया पठितम् अस्ति तस्य मनसि केवलं संस्कारः अस्ति यत् सोनेट् द्विविधं भवति एकं शेक्स्पीरियन् सोनेट् कथ्यते तत्र शेक्स्पीरियन् सोनेट् मध्ये भवति इदमपि स्मरामि यत् 8 पङ्क्तयः भवन्ति एकत्र 7 पङ्क्तयः भवन्ति अन्यत्र एकस्मिन् सोनेट् मध्ये एव 14 पङ्क्तयः भवन्ति परन्तु तेषां विभाजनं भवति 8 षट् च द्वितीयं भवति तस्य नाम न स्मरामि परन्तु तत्र भवति किं पङ्क्तिचतुष्टयम् अन्ते पङ्क्तिद्वयम् इत्थं 14 पङ्क्तयः भवन्ति इदं भवति सोनेट् इति परन्तु यथा मुक्तक इव तु नास्ति मुक्तक तु नास्ति न नमामि महोदय कथयतु तस्मिन् इह मृगस्य विषये अहं वक्तुकामः अस्मि इह मृगे तु प्रायः तत्र नायकः यः भवति स दिव्यायै नायकायै संघर्षरतो भवति तर्हि तस्मिन् सन्दर्भे जयद्रथः अथवा जयद्रथस्य या कथा वर्तते अथवा रावणस्य या कथा वर्तते तत्र तु इह मृगः न स्यात् यतोहि तत्र रसस्य सिद्धिः न भवति रसाभासस्य सिद्धिः वर्तते कृष्णस्य विषये तु रसस्य सिद्धिः वर्तते भाषा एव तु अस्ति इह मृगे रसः नास्ति रसः एव अस्ति यतोहि अहं पूर्वमेव उक्तवान् आसम् यत् आलम्बन विभावस्य अभावः अस्ति आलम्बन विभावे किं भवति यत् द्वयोः मध्ये यदि शृङ्गाररसः अस्ति नायकः नायिकाम् इच्छति नायिका नायकमपि इच्छति परन्तु यदि नायिका नायकं न इच्छति तदा शृङ्गारभाषा अतएव इह मृगे शृङ्गारभाषा एव भवति
तर्हि तर्हि भविष्यति तर्हि भविष्यति। वस्तुतः अस्य उदाहरणं स्यात् उदाहरणस्य वयं ज्ञानं कुर्मः यत् इत्थं कथा अस्ति तदा तस्य प्रतिपादनं सम्यक् भविष्यति। तत्र अस्माकम् अक्षमता एव अस्ति। सत्यं। महोदय तत्र नाटकानां रूपकाणां च विभाजनम् अङ्के भवति पुनः अत्रापि अङ्कः तर्हि तत्र द्वयोर्मध्ये किमपि वैशिष्ट्यम् अस्ति वा? एकं तु अस्ति एव तत्र यत् सः अध्यायरूपेण अस्ति एतत् रूपकम् अस्ति किन्तु तत्र किमपि इतोपि नहीं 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 हम तो उक्तवान् एव रामचन्द्र महोदयस्य अयमेव तु प्रश्नः आसीत्। सः तु इत्थमेव उक्तवान् यत् वीथि इति शब्दः अस्ति तर्हि वीथ्यङ्गानि पूर्वं जातानि सन्ति तर्हि तत्र वीथि इति शब्दः अस्ति अत्रापि वीथि शब्दः अस्ति तर्हि द्वयोः मध्ये भेदः अस्ति किम्? वस्तुतः भेदः अस्ति द्वयोः मध्ये साम्यं किमपि नास्ति। तथैव तत्र अङ्कः शब्दः अस्ति अत्र अङ्कः शब्दः अस्ति परन्तु द्वयोः मध्ये नाम साम्यम् अस्ति परन्तु भिन्नता अस्ति। अस्तु महोदय। भवतु अन्यः कोऽपि अन्यथा शान्तिपाठः भवेत्। पुनः परश्वः मिलामः। आं महोदय करोमि शान्तिपाठम्। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। सर्वेभ्यः नमः। नमो नमः महोदय। प्रणमामि सः। प्रणमामि आचार्य राम राम। नमो नमः महोदय।